नमः सर्वेभ्यः। अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अत्र अद्य एकः मुख्यः विषयः तस्मिन् विषये वक्तुम् इच्छामि। अत्र अस्ति एकं सुभाषितं, प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहिता विरमन्ति मद्याः विघ्नैर्मुहुर्मुहुरपि प्रतिहन्यमानाः प्रारभ्य उत्तमजनाः न परित्यजन्ति इति परिभाषा इति सुभाषितं वर्तते। तर्हि अत्र सुभाषितस्य अर्थः कः इति वयं पश्यामः चेत् मानवाः त्रिविधाः भवन्ति, मनुष्याः त्रिविधाः भवन्ति। तर्हि एकः अस्ति उत्तमः, अन्यः अस्ति मध्यमः, अन्यः अस्ति नीचः। तर्हि कः अत्र सुभाषितस्य आधारेण कः कीदृशः चेत् अत्र प्रथमतया अत्र उक्तं प्रारभ्यते न खलु विघ्नभयेन नीचैः। यः नीचः वर्तते कथं किमर्थं सः नीचः इति चेत् तस्य पुरतः एकं कार्यम् अस्ति। तर्हि सः किं चिन्तयति, इदं कार्यं बहु बृहत् अस्ति, अहं तु साधारणः मनुष्यः अस्मि, एतत् बृहत् कार्यम् अहं कर्तुं न शक्नोमि, कथं वा अहम् एतत् कार्यं कर्तुं शक्नोमि, कथम् अहं समापयितुं शक्नोमि इति यः चिन्तयति, यः विचिन्त्य कार्यस्य आरम्भमेव न करोति, तादृशमनुष्यः अस्ति नीचः। यतोहि तस्मिन् तादृशधैर्यं नास्ति, कार्यं कर्तुं धैर्यमेव नास्ति। सः चिन्तयति प्रारभ्यते न खलु विघ्नभयेन नीचैः। ते नीचाः कीदृशाः इति चेत् ते भयभीताः सन्ति। किमर्थं भयभीताः? विघ्नाः भवन्ति। यदा अहं कार्यारम्भम् अहं करोमि चेत् तदानीं विघ्नाः भवन्ति चेत् मम कार्यं समापयितुम् अहं न शक्नोमि इति कृत्वा तादृशभयेन ते जनाः कदापि कार्यारम्भं न कुर्वन्ति। तादृशजनाः एव नीचाः। अपि च तस्यानन्तरम् अस्ति मध्यमः, प्रारभ्य विघ्नविहता विरमन्ति मद्याः। तर्हि अत्र द्वितीयः समूहः वर्तते मध्यमाः। ते किं कुर्वन्ति इति चेत् ते कार्यारम्भं कुर्वन्ति इत्युक्ते कार्यारम्भं कर्तुं तेषां धैर्यं वर्तते, परन्तु यदा किञ्चित् व्यवधानं भवति, किञ्चित् लघु व्यवधानं भवति चेदपि तदानीं ते किं पश्यन्ति, तत्र बहु विघ्नाः सन्ति इति विचिन्त्य झटिति ते कार्यस्य स्थगनं कुर्वन्ति। ते चिन्तयति एतेषां विघ्नानां अहं पारयितुं न शक्नोमि, लङ्घयितुं न शक्नोमि इति कृत्वा ते कार्यं त्यजन्ति। तादृशजनाः ये कार्यारम्भं कृत्वा मध्ये एव कार्यं त्यजन्ति, ते जनाः मध्यमाः सन्ति। अपि च इदानीं विघ्नैर्मुहुर्मुहुरपि प्रतिहन्यमानाः प्रारभ्य उत्तमजनाः न परित्यजन्ति। तृतीयजनसमूहः अस्ति उत्तमाः। ते किं कुर्वन्ति इति चेत् विघ्नैर्मुहुर्मुहुरपि कार्यं न परित्यजन्ति। इत्युक्ते उत्तमजनाः किं कुर्वन्ति इति चेत् न केवलं कार्यारम्भं कुर्वन्ति, परन्तु तत्र विघ्नानां तरणं कुर्वन्ति, धैर्येण विघ्नानां तरणं कुर्वन्ति। तदानीं किं भवति इति चेत् तेषां यः सिद्धान्तः अस्ति, सिद्धान्तस्य त्यागं न कुर्वन्ति। सर्वदा सिद्धान्ते यदुक्तं तदेव ते कुर्वन्ति, तस्य त्यागं न कुर्वन्ति। तादृशजनाः उत्तमजनाः। कार्यारम्भम् अपि कुर्वन्ति, कार्यमध्ये विघ्नाः सन्ति चेत् तेषां सम्मुखीकृत्वा तेषां तरणमपि कुर्वन्ति। तादृशजनाः उत्तमजनाः। तर्हि वयम् अस्मिन् वर्गे ये स्मः, वयं कीदृशाः भवेयुः इति चेत्
वयं तु उत्तमाः एव भवेयुः। इत्युक्ते तत्र यदस्ति अस्माकं पुरतः कार्यं, योगनिष्ठजीवनम् इति कार्यं, तस्य आरम्भमपि कुर्मः। आरम्भं कृत्वा मध्ये विघ्नाः अवश्यं भवेयुः। इत्युक्ते मानवजीवनमेव एकः सङ्घर्षः अस्ति। सङ्घर्षं विना किमपि प्राप्तुं न शक्नुमः। सङ्घर्षाः भवेयुः, परन्तु तेषां तरणम् अपेक्षितमस्ति। मध्ये एतद् लघु विघ्नः अस्ति इति कृत्वा अहं त्यजामि इति कदाचित् न स्यात्। यतोहि अस्माकं लक्ष्यं किं? वयम् उत्तमाः भवेयुः। अस्माकं लक्ष्यं उत्तमाः भवेम इति तदर्थं तत्र उक्तं, ये उत्तमजनाः ते कदापि न परित्यजन्ति। कार्यारम्भं कृतं चेत् कदापि न परित्यजन्ति इति तादृशजनाः एव उत्तमजनाः। किमर्थम् उत्तमजनाः न परित्यजन्ति? कार्यस्य मध्ये किमर्थं न परित्यजन्ति? यतोहि तेषां प्रेरणा भवति। कस्मात् प्रेरणा इत्युक्ते परमपुरुषात् साक्षात् प्रेरणा भवति। यदहं प्रयत्नम् अवश्यं करोमि चेत् अग्रे अवश्यं गच्छामि, विघ्नाः अवश्यं भवन्ति, परन्तु तेषां सम्मुखीकृत्वा अहम् अग्रे सरामि इति तादृशधैर्यं, तेषां तादृशप्रेरणा भवति, परमपुरुषात् साक्षात् भवति इति कृत्वा ते अग्रे गन्तुं शक्नुवन्ति। इत्युक्ते ये जनाः चेष्टां कुर्वन्ति तेषां साहाय्यम् अवश्यं परमपुरुषः तेषां साहाय्यम् अवश्यं करोति। ये जनाः चेष्टामपि न कुर्वन्ति, केवलं चिन्तनं कुर्वन्ति यद् न करोमि चेत् कष्टं भवति अथवा विघ्नः भवति इति चिन्त्य कार्यमेव न कुर्वन्ति, तेषां साहाय्यं तु परमपुरुषः अपि न करोति। यतोहि यः अस्मिन् मार्गे प्रवृत्तः अस्ति, स्वयमागत्य साहाय्यं करोति। यदि इच्छा नास्ति तदानीम् अग्रगतिः न भवति। पशुजीवने एव अस्माकं व्यवहारः भवति। पशुजीवने एव युगान्तरं पशुजीवने एव वयं व्यस्ताः भवामः। तदर्थम् अस्माकम् अत्र शिक्षा का इति चेत् वयं सर्वे उत्तमाः भवेम। उत्तमाः भवामः चेत् तदानीं तत्र प्रेरणा अपि परमपुरुषात् साक्षात् प्रेरणा भवति। तदानीम् अस्माकम् अग्रगतिः भवति। आध्यात्मिकस्तरे अग्रगतिः भवति। प्रयत्नेन एव अग्रगतिः भवति। अत्र भगवद्गीतायामपि तदेव उक्तं खलु, अभ्यासेन कौन्तेय। अभ्यासः आवश्यकः अस्ति। क्लेशः अस्ति, कष्टमस्ति इति कृत्वा तत्र त्यजामः चेत् तत्र न कोऽपि लाभः। अतः ये जनाः अत्र सन्ति, अपि च ये जनाः तत्र ध्वनिमुद्रणं शृण्वन्ति, तेषां कृते अपि अहं वदामि, तर्हि यदा आरब्धं तस्य मध्ये त्यागः न करणीयः। अस्माभिः त्यागः न करणीयः। त्यागेन न कोऽपि लाभः। त्यागं कुर्मः चेत् तदानीं तत्र परमपुरुषः अपि साहाय्यं कर्तुं न आगच्छति। यदि वयं दृढनिश्चयाः भवामः तदानीं किं भवति इति चेत् परमपुरुषः अपि स्वयम् आगत्य अस्माकं हस्तं नीत्वा अग्रे गच्छति इति कृत्वा तदर्थम् अस्माकं हृदि भक्तिः भवेत्, श्रद्धा भवेत्। यदि परमपुरुषे श्रद्धा अस्ति तदानीं कदापि केनापि विघ्नेन किमपि कर्तुं न शक्यते। यदि श्रद्धा भक्तिः वर्तते तदानीम् अवश्यम् अस्माकं मनसि दृढनिश्चयः भवति यद् अयं विघ्नः, तेन विघ्नेन किमपि कर्तुं न शक्यते, यतोहि परमपुरुषः मम पार्श्वे अस्ति, मम समीपे अस्ति, मयि परमपुरुषः वर्तते इति मम प्रत्येकस्मिन् क्षणे परमपुरुषः वर्तते इति तादृशदृढनिश्चयः भवति चेत् तत्र केनापि विघ्नेन किमपि कर्तुं न शक्नुमः। वयम् अवश्यम् उत्तमाः भवामः एव। तदर्थम् अस्माकं हृदि किं भवेत् इति चेत् भक्तिः भवेत्, प्रेमा भवेत्, परमपुरुषस्य कृते प्रेमः भवेत्। एवम् अस्ति चेत् तदानीं किं भवति, अस्माकम् अग्रगतिः अवश्यं भवति। तर्हि यः भक्तः अस्ति तस्य कृते आम्रफलमपि लभ्यते, तस्य खादनमपि भवति। यतोहि आम्रफलस्य खादनम् इत्युक्ते परमपुरुषस्य आस्वादः, इत्युक्ते तत्र आनन्दः, परमपुरुषस्य साधनाद्वारा आनन्दः अवश्यं लभ्यते। मनसि भक्तिभावः, दृढनिश्चयः वर्तते चेत्
परन्तु एतत् सर्वं नास्ति चेत् तदानीम् अग्रगतिः न भवति। केवलं पशुजीवने वयं व्यस्ताः भवामः, तेन न कोऽपि लाभः। प्रतिदिनं कुर्मः, खादामः, किमपि बहिः गत्वा किमपि चलनचित्रं पश्यामः अथवा तत्र अन्यत्र गत्वा किमपि खादामः, एवमेव अस्माकं जीवनं व्यर्थं भवति। परन्तु तत्तु अस्माकं लक्ष्यं नास्ति खलु। इत्युक्ते तद्वयं कुर्मः चेत् आनन्दः लभ्यते वा, तेन कारणेन आनन्दः लभ्यते वा इति चेत् तेन यद् पशुजीवनेन आनन्दः लभ्यते चेत् सर्वे तत्रैव व्यस्ताः भवन्ति। परन्तु पशुजीवनेन आनन्दः न लभ्यते। पशुजीवनेन केवलं सुखं दुःखं सुखं दुःखं सुखं दुःखं। यदि किमपि खादामः बहु सम्यक् अस्ति, परन्तु अग्रिमक्षणे तद् नास्ति, इदानीं मम पार्श्वे नास्ति, तर्हि पुनः दुःखं भवति। ओ बहु सम्यक् आसीत्, इतोपि मम कृते आवश्यकमस्ति इति तादृश इच्छा भवति। अतः तत्र लौकिकवस्तुभ्यः निरन्तरसुखं न लभ्यते। निरन्तर आत्यन्तिकदुःखनिवृत्तिः न भवितुम् अर्हति लौकिकवस्तुभ्यः, अथवा लौकिकमनुष्येभ्यः अपि आत्यन्तिकदुःखनिवृत्तिः न भवति। इत्युक्ते मम पुत्रः अस्ति, मम पुत्री अस्ति, मम पतिः अस्ति, मम बन्धुः अस्ति, एतत् सर्वम् अस्ति चेत् पर्याप्तं वा? वयं आनन्दिताः भवामः वा? न खलु। ते सर्वे सन्ति चेदपि अस्माकं दुःखं भवति खलु, ते न सन्ति चेदपि दुःखं भवति। अतः लौकिकवस्तुभ्यः यद्यद् पञ्चभूतैः निर्मितम् अस्ति तस्मात् अस्माकं निरन्तरसुखं कदापि न लभ्यते। किं करणीयम् इति चेत् तत्र अनन्तेषणा अस्माभिः जागरणीया। अनन्तेषणा यदा जागरिता भवति तदानीम् अस्माकं वयं योगनिष्ठजीवने प्रवृत्ताः भवामः, साधनायां प्रवृत्ताः भवामः, चेष्टां कुर्मः, उत्तमाः भवितुं चेष्टां कुर्मः, तदानीम् अवश्यमेव आनन्दः अवश्यं लभ्यते। अस्यां दिशि ये प्रवृत्ताः तेषां कृते आनन्दः अवश्यं लभ्यते। इत्युक्ते योगः इति जीवात्मा परमात्मनोः ऐक्यं, यदा ऐक्यं भवति, यदा समाधिः भवति तदानीमेव आनन्दः लभ्यते इति नास्ति, तथा नास्ति। यः पुरुषः अस्मिन् मार्गे प्रवृत्तः अस्ति तस्य कृते अपि आनन्दः लभ्यते। यस्मिन् दिने, इत्युक्ते एकैकं सोपानं यदा वयं पूरयामः तदानीम् आनन्दः लभ्यते। इत्युक्ते तत्र भौतिकस्तरे यदा वयं पश्यामः, यदा वयं सात्विक आहारं खादामः तदानीम् अस्माकं शरीरं बहु सम्यक् भवति, कुत्रापि रोगः न भवति, कुत्रापि क्लेशः न भवति, कुत्रापि वयं क्लेशाः न अनुभवामः। तदानीं तत्रापि आनन्दः अस्ति खलु, आनन्दः अस्ति। भौतिकस्तरे अपि आनन्दः अस्ति। क्षणे तत्र क्रमेण वयं पश्यामः चेत्, आसनानि कुर्मः चेत् शरीरं सम्यक् भवति, तदानीं पुनः आनन्दः लभ्यते। पुनः साधनां कुर्मः चेत् पुनः अस्मिन् मार्गे प्रत्येकस्मिन् सोपाने यदा वयं तस्मिन् सोपाने प्रवृत्ताः भवामः तदानीं तत्र आनन्दः अवश्यं लभ्यते। लभ्यते। अयं मार्गः, अस्मिन् मार्गे वयं प्रवृत्ताः भवामः चेत् आनन्दः लभ्यते एव इति उक्त्वा इदानीम् अस्माकं करपत्रं प्रति वयं गच्छामः। तर्हि अत्र अस्माकं विषयः आसीत्, अयं संसारः कः इति विषयः आसीत्। तर्हि वयं जानीमः ब्रह्म इति यः शब्दः अस्ति, ब्रह्म तत्र प्रकृतिः पुरुषः द्वयोः मिलित्वा ब्रह्म इति नामकरणम् अस्ति। अनन्तरं तत्र मनुष्यस्तरे अथवा जीवस्तरे जीवात्मा इत्यपि वर्तते। तर्हि जीवात्मा अपि च ब्रह्म, अनयोः भेदः अस्ति वा इति चेत् अनयोः भेदः नास्ति। ब्रह्म अपि अनादि अनन्तसत्ता, जीवात्मा अपि अनादि अनन्तसत्ता। तर्हि इदानीम् अस्माकं प्रश्नः आसीत्, ब्रह्म प्रथमं ब्रह्म आगतं वा अथवा जीवात्मा प्रथमम् आगतः वा इति अस्माकं प्रश्नः आसीत्। इत्युक्ते ब्रह्म तत्र सर्वेषां जीवात्मानां, इत्युक्ते यद् व्यक्तिकृतानि जीवात्मनः, व्यक्तिकृताः जीवात्मनः मिलित्वा एव अत्र ब्रह्म इति नामकरणम् अस्ति। तर्हि ब्रह्म इति प्रथमम् अस्ति वा अथवा जीवात्मा इति प्रथमम् अस्ति वा इति प्रश्नः आसीत्। वयं पश्यामः चेत् अत्र
तत्र जीवात्मा अपि अनादि अनन्तसत्ता अस्ति। प्रत्येकं जीवस्य एकः जीवात्मा अवश्यम् अस्ति, परन्तु तत्र पश्यामः मनुष्यः इति या श्रेणी अस्ति, मनुष्यः इति या श्रेणी, सा श्रेणी तु कारणरहिता नास्ति। मनुष्यस्य कारणम् अवश्यमस्ति। मनुष्याः अस्यां पृथिव्याम् आदौ अपि तेन आसन्। इत्युक्ते तत्र प्रथमतया तत्र सृष्टिः कथं जाता इति चेत् प्रथमतया तत्र आत्मनः आकाशः सम्भूतः। आत्मा अस्ति, परमपुरुषः अस्ति, परमपुरुषात् आकाशः सम्भूतः, आकाशात् वायुः जातः, वायोः अग्निः जातः वायुतः, अनन्तरम् अग्नेः जलम्, अग्नितः जलं जातं, जलात् तत्र पृथ्वी जाता। यदा पृथ्वी जाता तदनन्तरं तत्र भिन्नभिन्नजीवाः आगताः। प्रथमतया तत्र एककोशिकजीवाः, तदनन्तरं तत्र मनुष्याः आगताः। तर्हि तत्र जीवात्मा तु मनुष्यात् पूर्वमपि जीवात्मा आसीत्। मनुष्ये जीवात्मा वर्तते, मनुष्यस्य कारणं वर्तते, परन्तु जीवात्मा तु मनुष्यात् पूर्वमपि आसीत्। तर्हि यदा मनुष्यशरीरं प्राप्तं, यदा मनः अस्माभिः प्राप्तम् अस्मिन् शरीरे, तर्हि तत्र जीवात्मनः प्रतिबिम्बः, अत्र परमात्मनः प्रतिबिम्बः अस्माकं मनसि भवति इति कृत्वा तत्र जीवात्मा तदानीं तस्य प्रकटीकरणं भवति। पूर्वमपि आसीत्, यदा अस्माकं मानवशरीरं लब्धं तदानीं जीवात्मनः प्रकटीकरणं भवति। तर्हि वयं वक्तुं शक्नुमः परमपुरुषः एकः, सः अनादिः अनन्तः, सः एव समग्ररूपेण सर्वेषां जीवात्मानां समग्ररूपेण परमात्मा वर्तते। तर्हि तस्मात् चैतन्यात् एव सृष्टिः जाता। तर्हि तत्र प्रथमतया तु ब्रह्म एवं रूपेण तत्र जीवात्मानां इत्युक्ते बहुलरूपेण ब्रह्म न आसीत्, परन्तु बहुगुणितः अभवत्। तर्हि प्रत्येकं शरीरे, प्रत्येकं जीवे एकः जीवात्मा वर्तते। तर्हि मनुष्याः अपि स्वस्य जीवात्मा परमपुरुषात् एव मनुष्याः प्राप्ताः। जीवात्मा मनुष्यैः आत्मा प्राप्तः इत्युक्तं। तर्हि अत्र इत्युक्ते मनुष्याः तु अनादि अनन्तसत्ता नास्ति। मनुष्याणाम् आदिः अपि वर्तते, अन्तः अपि वर्तते। तेषाम् आदिः पृथिव्याः उपरि तस्य नैर्भर्यं वर्तते। तेषाम् उत्पत्तिः पृथ्वीतः तेषाम् उत्पत्तिः जाता। तर्हि ते तत्र चैतन्यम् अपि पृथ्वीतः एव ते प्राप्ताः। इत्युक्ते तत्र अस्माभिः दृष्टं यत् क्षीरे नवनीतम् अस्ति, परन्तु द्रष्टुं न शक्यते, परन्तु तस्य मतनं यदा कुर्मः तदानीं तत्र नवनीतं लभ्यते। तस्मिन् वर्तते इति कृत्वा अस्माभिः लब्धं नवनीतं, क्षीरे नास्ति चेत् न प्राप्तुं शक्यते। एवं पृथिव्यां चैतन्यं वर्तते इति कृत्वा मनुष्यैः चैतन्यं प्राप्तं न शक्यते। तर्हि पृथिव्यां चैतन्यं कुतः आगतम् इति चेत् पृथिव्यां चैतन्यं तत्र जलात् पृथिव्यां चैतन्यम् आगतं। जले चैतन्यं कथम् इति चेत् तत्र अग्नितः जले चैतन्यम्, अग्नौ चैतन्यं कथम् इति चेत् तत्र वायुतः चैतन्यम् आगतं। वायौ कथम् इति चेत् आकाशतः चैतन्यम् आगतम्। आकाशे चैतन्यं कथम् इति चेत् साक्षात् परमपुरुषस्य एव आकाशरूपेण प्रकटीकरणं जातम्। इत्युक्ते तत्र प्रत्येकं भूतं वयं पश्यामः चेत् तत् प्रत्येकं भूतं तु चैतन्यम् एव, चैतन्यस्य परिवर्तित
रूपम् अस्ति चैतन्यस्य प्रकटीकरणं भिन्नभिन्नरूपेण आकाशरूपेण वायुरूपेण तर्हि इदानीं मनुष्यरूपेण चैतन्यस्य प्रकटीकरणं तत् चैतन्यं कुतः लब्धम् इति चेत् पूर्वस्मात् तत्र पृथ्वीतः एव चैतन्यं मनुष्यैः लब्धम् इति वक्तुम् अस्माभिः शक्यं तर्हि एतावता अस्माभिः दृष्टम् अत्र कोऽपि संशयः अस्ति वा प्रिया भगिनी अवगतं वा आं भगिनि अस्तु तर्हि इदानीं किञ्चित् अग्रे गच्छामः दृश्यते वा मम स्क्रीन् आम् महोदय स्क्रीन् दृश्यते अस्तु अत्र अस्मात् परिच्छेदात् अत्र शान्ता भगिनी पठितुमिच्छति वा शान्ता भगिनी अस्ति वा अस्तु तर्हि विजया भगिनी पठतु आं महोदय मनुष्याः आरम्भहीनाः न सन्ति यतः तेषाम् उत्पत्तिः पृथ्व्याः आश्रिता अस्ति यदि ते पृथिव्याः उत्पन्नाः सन्ति तर्हि तेषां जीवात्मा अपि पृथिव्याः एव प्राप्तः स्यात् ते अन्यस्याः सत्तायाः प्राप्तुं न शक्तवन्तः अतः पृथिव्याम् अपि चैतन्यम् अवश्यं स्यात् यथा घृतं क्षीरात् प्राप्तुं शक्यते यतोहि घृतं क्षीरे विद्यते इत्यतः तथैव पृथिव्यां जीवात्मा विद्यते अन्यथा पृथिव्याः प्राप्तस्य मानवशरीरस्य जीवात्मा न भवितुम् अर्हति घृतं क्षीरे भवति चेदपि यावत् मतनयन्त्रस्य साहाय्येन पृथक् न भवति तावत् घृतत्वेन परिचयः कर्तुं न शक्यते तदैव जीवात्मा पृथिव्याम् अज्ञातः अथवा सुप्तः भवति यदा मानवमनः तस्य प्रतिबिम्बार्थं निर्मितं भवति तदा एव जीवात्मा प्रतीयमानः भवति अतः पृथिव्याम् अपि चैतन्यं विद्यते इति स्वीकारणीयमेव पृथिवी सूर्यात् निर्मितमस्ति तथा च सूर्यः केवलम् अग्निगोलकः अस्ति यस्य अस्तित्वं मुख्यतया वायवीयभूते दृश्यमानानां केषाञ्चन वायूनाम् आश्रितं भवति अतः सूर्यः स्वस्य अस्तित्वार्थं वायुभूतस्य अस्तित्वम् आश्रितः तस्मात् उत्पन्नः च अस्ति तथैव वायुभूतम् आकाशभूताश्रितं यतः यदि आकाशः नास्ति तर्हि वायोः अस्तित्वार्थं स्थानं न स्यात् वायोः उत्पत्तिस्थानम् आकाशभूते प्राप्तुं शक्यते आकाशभूतः एव स्रोतः अस्ति वायोः सूर्यस्य पृथिव्याः ततः मानवस्य च इदानीम् अत्र मनुष्याः आरम्भहीनाः न सन्ति यतः तेषाम् उत्पत्तिः पृथिव्याः आश्रिता अस्ति मानवः स्वयं न आगतः अत्र उत्पत्तिस्थानं तु पृथिव्याः आश्रिताः अस्ति इति तत्र दत्तम् इदानीम् अत्र ते पृथिव्याः उत्पन्नाः सन्ति तर्हि तेषां जीवात्मा अपि पृथिव्याः एव प्राप्तः स्यात् पृथिव्याः एव जीवात्मा जीवन्ति अतः तत्र पृथिव्याः उत्पन्नाः यत् भवन्ति तत्र जीवात्मा अपि पृथिव्याः एव प्राप्तः अन्यस्याः सत्तायाः प्राप्तुं न शक्नुवन्तः
अतः पृथिव्याम् अपि चैतन्यम् अवश्यं स्यात्। यदि मानवाः जीवात्मा मनुष्याः पृथिव्याम् उत्पन्नाः भवन्ति, अत्र चैतन्यं पृथिव्याम् अपि भवितुम् अर्हति। यथा घृतं क्षीरात् प्राप्तुं शक्यते, यतोहि घृतं भवितुमर्हति इति न, भवितुमर्हति भवति एव। आम्, इदानीम् अत्र वयं क्षीरं पश्येम, अत्र घृतं कुत्र भवति इति वयं दृढतया अत्र दर्शयितुं न शक्नुमः, परन्तु घृतं क्षीरात् एव अस्ति विद्यते इत्यतः इति अर्थः एव। तदेव पृथिव्यां जीवात्मा विद्यते, अन्यथा पृथिव्याः प्राप्तस्य मानवशरीरस्य जीवात्मा न भवितुम् अर्हति। अत्र तदेव भवति, यथा उदाहरणरूपेण घृतं क्षीरे भवति इति, तदेव पृथिव्यामपि जीवात्मा विद्यते इति। घृतं क्षीरे भवति चेदपि यावत् मतनयन्त्रस्य साहाय्येन पृथक् न भवति तावत् घृतत्वेन परिचयः कर्तुं न शक्यते। अत्र मिश्रणं भवति एव। अत्र दधि अस्ति, तत्र घृतम् अस्ति इति अत्र पृथक्तया वक्तुं न शक्नुमः। मतनयन्त्रस्य साहाय्येन एव एतत् सर्वं भवितुम् अर्हति। अनन्तरं यदा मानवमनः तस्य प्रतिबिम्बार्थं निर्मितं भवति, तदा एव जीवात्मा प्रतीयमानः भवति। मानवमनः तस्य प्रतिबिम्बार्थम् अत्र आभासम् अस्ति। यदा सूर्यः उपरि अस्ति, जले अत्र आगत्य प्रतिबिम्बार्थम् अत्र निर्मितं भवति, आभासं भवति अत्र तत् स्थाने, तदा एव जीवात्मा अपि प्रतीयमानः भवति। अतः पृथिव्याम् अपि चैतन्यं विद्यते इति स्वीकरणीयमेव। यत्र मनुष्याः जीवन्ति पृथिव्यां, तत्रापि अत्र चैतन्यं भवति इति वयं स्वीकरणीयमेव। पृथिवी सूर्यात् निर्मितमस्ति, तथा सूर्यः केवलम् अग्निगोलकः अस्ति। सूर्यः अग्निगोलकः अस्ति, अनन्तरम् अत्र सूर्यात् निर्मितमस्ति पृथिवी अपि। अस्तित्वं मुख्यतया वायवीभूते दृश्यमानानां केषाञ्चन वायूनाम् आश्रितं भवति। सूर्यात् वायुः उत्पत्तिः भवति, अनन्तरं सूर्यः स्वस्य अस्तित्वार्थं वायुभूतस्य अस्तित्वम् आश्रितः एव भवति। अतः अत्र क्रमेण आकाशात् सूर्यः भवति, सूर्यात् वायुः भवति, आश्रित्वम् अत्र अस्ति, अस्तित्वमपि अत्र आश्रितरूपेण भवति इति, उत्पन्नः अस्ति इति। तदेव वायुभूतम् आकाशभूताश्रितं, यतः यदि आकाशः नास्ति चेत् तत्र वायोः अग्न्योः अस्तित्वं स्थानं न स्यात् इति। वायोः उत्पत्तिस्थानम् आकाशभूते प्राप्तुं शक्यते, अतः आकाशभूतः एव स्रोतः अस्ति, वायोः आश्रितं भवति सूर्यस्य, पृथिव्याः, ततः मानवस्य च। अत्र क्रमेण एव अत्र आश्रित्वं भवति। आकाशात् अग्नि, आकाशात् वायोः अग्नि, अग्न्यात् अत्र स्पर्शं भवति, अनन्तरम् अत्र पृथिवी, एतत् सर्वाणि अत्र आश्रित्वरूपेण एव भवति। अतः आकाशभूतः एव अत्र स्रोतः अस्ति इति तत्र दत्तं महोदय। समीचीनम्। इत्युक्ते अत्र केवलं क्रमः अस्ति। यथा तत्र घृतं क्षीरे वर्तते, परन्तु घृतं न दृश्यते खलु, क्षीरे घृतं न दृश्यते, परन्तु यदा क्वथनम् अथवा मतनं कुर्मः, क्षीरस्य मतनं कुर्मः, तदानीं तत्र घृतं वर्तते इति प्रमाणं लभ्यते खलु। यथा प्रमाणं लभ्यते तथैव अत्रापि क्रमः एव प्रदर्शितः अस्ति। तर्हि कस्मात् मानवाः आगताः इत्युक्ते तेषां नैर्बर्यं कुत्र अस्ति इति चेत् तेषां नैर्बर्यं पृथिव्याम् अस्ति। पृथ्वीतः एव मानवाः आगताः इत्युक्ते तत्र मानवाः आगताः, मनुष्येषु चैतन्यं वर्तते इति वयं जानीमः। मनुष्येषु चैतन्यं वर्तते, तर्हि मनुष्येषु चैतन्यं वर्तते चेत् तद् चैतन्यं कुतः आगतम्
इति वयं पश्यामः चेत् तत् चैतन्यम् अवश्यं हि पृथिव्यां तत् चैतन्यं स्यात्। किमर्थं चेत् यथा घृतं क्षीरे वर्तते, मतनं क्रियते चेत् तत्र घृतं लभ्यते, तर्हि क्षीरे वर्तते इति कृत्वा तत्र लब्धम्। एवं मनुष्येषु चैतन्यं जीवात्मा, कुतः जीवात्मा लब्धः इति चेत् अवश्यं पृथिव्यां स्यात्। तदर्थमेव तैः मनुष्यैः चैतन्यं प्राप्तं। तर्हि पृथिव्यां कुतः आगतं चैतन्यम् इति चेत् वयं क्रमेण पूर्वस्मिन् भूते वयं द्रष्टुं शक्नुमः। तर्हि वयं द्रष्टुं शक्नुमः यत् परमात्मनः एव, परमपुरुषस्य एव परिवर्तितरूपाणि एतानि सर्वाणि सन्ति। प्रकृतेः प्रभावात् परमपुरुषस्य एतानि सर्वाणि परिवर्तितरूपाणि सन्ति। परमपुरुषः एव आकाशरूपेण सम्भूतः, परमपुरुषः एव वायुरूपेण, आकाशात् वायुरूपेण सम्भूतः। एवं रीत्या क्रमेण वायुतः अग्निरूपेण परमपुरुषः एव सम्भूतः, अग्नितः जलरूपेण सम्भूतः। तदनन्तरं यदा मनुष्यशरीरं प्राप्तं, तदानीं तत्र किं भवति इति चेत् एकः एव पुरुषः प्रतिबिम्बितः भवति। यथा प्रत्येकं शरीरे परमपुरुषः प्रतिबिम्बितः भवति। यथा वयम् एकं पुष्पं स्वीकुर्मः, तत्र सर्वत्र वर्तुल आकारेण सर्वत्र दर्पणानि वयं स्थापयामः। we take one flower and place mirrors everywhere all around, then that one flower, एकं पुष्पं प्रतिबिम्बितं भवति खलु, प्रत्येकस्मिन् दर्पणे प्रतिबिम्बितं भवति। तर्हि प्रत्येकं दर्पणम् एकं मनः इति वयं चिन्तयितुं शक्नुमः। प्रत्येकं दर्पणः एकं मनः इति वयं चिन्तयामः चेत् तर्हि एकः एव पुरुषः सर्वेषु मनस्सु सः प्रतिबिम्बितः यथा अस्ति, तथा यथा तत्र पुष्पं प्रतिबिम्बितं वर्तते प्रत्येकस्मिन् दर्पणे, तथैव एकः पुरुषः प्रत्येकस्मिन् मानवशरीरे यत् मनः वर्तते तत्र पुरुषः प्रतिबिम्बितः वर्तते इति वयम् अवगन्तुं शक्नुमः। अस्तु, आं भवतु। तर्हि अत्र इत्युक्ते क्रमेण एकस्य इत्युक्ते पूर्वं यद् भूतमस्ति तस्मिन् नैर्बर्यं वर्तते। एवं रीत्या प्रत्येकं भूतमपि पूर्वं यद् भूतमस्ति तस्य नैर्बर्यं वर्तते इति वयं द्रष्टुं शक्नुमः। इत्युक्ते तत्र क्रमेण कार्यकारणभावः वर्तते इति वयं द्रष्टुं शक्नुमः। एकः अपरस्मात् आगतः इति वयं द्रष्टुं शक्नुमः। परन्तु अन्ततो गत्वा यदा मनुष्याः आगताः पृथिव्यां, तदानीं तेषां चैतन्यं कुतः आगतम् इति चेत् पृथ्वीतः एव आगतम् इति अस्माभिः अङ्गीकर्तव्यं भवति। अस्तु, समीचीनम्। अत्र किं शान्ता भगिनी पठितुमिच्छति वा? पठामि भगिनि। नमस्कारः। नमस्कारः, पठतु। आम्, मनुष्ये अनुचैतन्यं भवति, अतः आकाशभूते अपि तत् चैतन्यं भवति। यदि आकाशभूतस्य चैतन्यं नासीत् तर्हि तस्मात् निर्मितस्य मनुष्यस्य चैतन्यं कथं वा स्यात्? आकाशभूतः स्थूलः अस्ति, तस्य आकारः नास्ति, तस्य च परिमाणं मातुं न शक्यते, तस्मिन् किमपि नास्ति, तथापि आकाशः स्थूलः इत्युच्यते, यतः शब्दः तथा गन्तुं शक्नोति। तस्मिन् आकाशे ध्वनितरङ्गान् निर्मातुं शक्यते इति वास्तविकता एव दर्शयति यत् तस्मिन् किमपि अवश्यमेव स्यात् येन ध्वनितरङ्गाः सम्भवन्ति, अपि च येन आकाशभूतः स्थूलः इति चरित्रं प्राप्नोति। यद्यपि आकाशभूतः स्थूलः इति कथ्यते, तथापि तस्मिन् स्थूलः पदार्थः नास्ति। आकाशभूतः तु शून्यः, जडः अथवा केवलम् अन्तरिक्षम् अस्ति।
परन्तु तर्केण एतत् स्वीकरणीयं यत् तस्मिन् चेतना अस्ति, अन्यथा आकाशभूतात् निर्मिताः मानवाः चैतन्यं प्राप्तुं न शक्नुवन्ति। अतः आकाशे एकमात्रसत्ता या भवितुम् अर्हति सा चैतन्यम् एव। अतः आकाशे एकमात्रसत्ता या भवितुम् अर्हति सा चैतन्यम् एव। यथा हिमे जलं प्राप्नुमः, यथा तत् जलनिर्मितं, तस्मिन् हिमे जलं विना अन्यत् किमपि नास्ति, तथा आकाशभूते चैतन्यं विना अन्यत् किमपि नास्ति। अतः आकाशभूतं चैतन्येन निर्मितः स्यात्। चैतन्यं ब्रह्मणि अस्ति, तथा आकाशभूतस्य उत्पत्तिः केवलं ब्रह्मणि एव स्यात्। यथा विश्वस्य अन्यपदार्थाः तथा आकाशभूतः वा व्योमतत्त्वं वा ब्रह्मणः उत्पन्नम्। यथा वायुः, अग्निः, जलं, पृथिवी, सम्पूर्णवनस्पतिः, पशुराज्यं च इत्येतेषां सर्वेषां केवलम् आकाशभूतात् एव उत्पत्तिः इति दर्शितम्। तस्मात् अखिला सृष्टिः केवलं ब्रह्मणा एव भवति। ब्रह्म एव जगतः सृष्टेः कारणम्। भगिनी वदति वा? परिश्रमं करोमि। वयं इतस्तः पश्यामः आकाशात् वायु, वायुवात् अग्निः, अग्न्यात् जलं, जलात् पृथ्वी इति। आकाशभूतं यदि वयं स्वीकुर्मः, तस्मात् तत् सर्वं व्यापकम् अस्ति, स्थूलम् अस्ति। तत् ब्रह्मणात् स्थापितमस्ति, निर्मितमस्ति। तस्मात् चैतन्यम् अस्ति इति वयं स्वीकरणीयम्। किमर्थं चेत् तस्मात् एव अन्यभूतानि निर्मितानि। तस्य परिमाणं नास्ति, शब्दम् अस्ति, आकाशात् वायुः अस्ति, वायुवात् शब्दम् उत्पत्ति सम्भवति, ध्वनि सर्वे सर्वं व्याप्तमस्ति वायुरूपेण। सूर्यात् वायुवात् अग्निः सूर्यरूपेण वयं स्वीकुर्मः। सूर्यः अग्निभूतस्य एकं ब्रह्मरूपमस्ति। तस्मिन् चैतन्यात् एव जलं प्राप्तुं शक्नुमः। जलात् एव पृथिवी, यथा हिमे वयं जलं लब्धुं शक्नुमः, तस्मात् एव एवं मनुष्यरूपेण मनुष्यस्य एव एकमेकं मनुष्ये मनसि मनसः इति चैतन्यं पुरुषस्य एव एकम् अंशः अस्ति। तादृशं दर्शितुं मम शक्नुमः इति अहं कथयितुम् इच्छामि। समीचीनं भगिनि, समीचीनम्। इत्युक्ते सकलं इत्युक्ते अखिला सृष्टिः ब्रह्मणः एव सृष्टिः जाता। अखिला सृष्टिः ब्रह्मणः एव जाता इति वयं वक्तुं शक्नुमः। अत्र किम् उक्तम् इति चेत् अत्र मनुष्यस्य आदिः वर्तते, अन्तः अपि वर्तते, मनुष्ये चैतन्यं वर्तते। तत् चैतन्यं कुतः आगतम् इति चेत् तत् चैतन्यं वयं क्रमेण पश्यामः चेत् आकाशात् एव तत् चैतन्यम् आगतं। तत्र क्रमेण आकाशात् वायुः, वायोः अग्निः, अग्नेः जलं, जलात्
पृथिव्यां चैतन्यम् अस्ति तर्हि तस्मात् एव मनुष्यैः चैतन्यं प्राप्तम् इति उक्तं। तर्हि मूले तु आकाशे स्यात् चैतन्यं स्यात्। आकाशस्य स्वरूपं कथमस्ति आकाशस्य दर्शनं न शक्यते, तस्मिन् किमपि नास्ति। तथापि तत् स्थूलम् इति किमर्थं तत् आकाशः स्थूलभूतः इति किमर्थं वदामः, यतोहि तस्मिन् शब्दस्य गतिः भवति, शब्दस्य प्रयाणं भवति आकाशे, तस्मिन् शब्दः गच्छति इति कृत्वा आकाशः स्थूलः। शब्दस्य तु श्रवणम् अस्माकं भवति खलु, आकाशे शब्दतन्मात्रा वर्तते इति कृत्वा आकाशः स्थूलः। तर्हि आकाशे यः शब्दः अस्ति तस्य श्रवणं भवति इति कृत्वा आकाशः स्थूलभूतः इति वयं वदामः। यद्यपि आकाशे किमपि नास्ति, परन्तु मनुष्येषु चैतन्यं वर्तते चेत् तत्तु तस्य चैतन्यं क्रमेण पूर्वम् आकाशे स्यात्, नो चेत् मनुष्येन कथं चैतन्यं प्राप्तुं शक्यते। तर्हि केवलं एका सत्ता यत्र चैतन्यं भवेत् इति चेत् आकाशात् एव तत्र चैतन्यं मनुष्यैः प्राप्तं स्यात्। यथा हिमः अस्ति चेत् तत्र हिमे यत् जलं वर्तते तत् जलमेव, हिमरूपेण यद्यपि वर्तते तथापि तत्र जलमेव अस्ति। एवं तत्र जलस्य एव भिन्नभिन्नरूपाणि, हिमरूपम् एकं परिवर्तितरूपम् अस्ति जलस्य। एवं परमपुरुषस्य परिवर्तितरूपम् अस्ति वायुः, तस्य परिवर्तितरूपम् अस्ति जलं, तस्य परिवर्तितरूपम् इति भिन्नभिन्नपरिवर्तितरूपाणि सन्ति। यथा जलस्य लौकिक उदाहरणं पश्यामः चेत् यथा जलस्य परिवर्तितरूपं हिमखण्डः, एवं परमपुरुषस्य एतानि सर्वाणि परिवर्तितरूपाणि प्रकृतेः प्रभावात् इति कृत्वा आकाशे किमपि अन्यत् किमपि नास्ति, आकाशे केवलं चैतन्यमेव अस्ति। आकाशः चैतन्यात् आकाशः निर्मितः अस्ति। तर्हि तादृश आकाशे यद् चैतन्यं वर्तते तत् कुतः तत् चैतन्यम् आगतम् इति चेत् ब्रह्मणः एव आगतं। तर्हि मूले ब्रह्मणि एव चैतन्यम् अस्ति, तस्मात् ब्रह्मणि एव पुरुषः अस्ति, तस्मात् एव सर्वत्र चैतन्यम् आगतं। तदेव चैतन्यं, ब्रह्मणि यत् चैतन्यम् अस्ति तस्यैव परिवर्तितरूपाणि एतानि सर्वाणि सन्ति। तर्हि तत्र आकाशस्य, वायोः, अग्नेः, जलस्य, पृथ्व्याः अपि च सर्वेषां वनस्पतीनां, पशूनां, मनुष्याणां सर्वेषां स्रोतः कुतः इति चेत् आकाशात् एव। तर्हि आकाशे चैतन्यं कुतः इति चेत् ब्रह्मणः एव आकाशे चैतन्यम् आगतं। तर्हि अस्माभिः अङ्गीकरणीयं तत्र सम्पूर्णा सृष्टिः चेत् ब्रह्मणः एव आगता सृष्टिः। तर्हि ब्रह्म एव मूलकारणम् अस्ति, जगत् सृष्टेः मूलकारणं ब्रह्म एव, उपादानकारणम् अस्ति, निमित्तकारणमपि अस्ति। ब्रह्म एव स्वयं सामग्री, पुरुषः एव सामग्री अस्ति, पुरुषः एव परिवर्तितरूपेण जगद्रूपेण पुरुषः एव स्थितः अस्ति। तत्र सामग्री अपि पुरुषः, उपादानकारणमपि पुरुषः, निमित्तकारणं जगतः तत्र निर्माणं केन कृतम् इति चेत् पुरुषेण एव कृतं। तर्हि सः एव पुरुषः उपादानकारणं निमित्तकारणं च वर्तते। तर्हि अत्र यथा तत्र घृतं क्षीरात् आगतम् इति अस्माभिः अङ्गीक्रियते, अपि प्रमाणमपि लभ्यते। एवम् अत्र आकाशात् चैतन्यं मनुष्येषु लब्धम् इति अस्माभिः अङ्गीकरणीयम्। आकाशे कुतः लब्धम् इति चेत् साक्षात् ब्रह्मणः एव आगतं। तर्हि अत्र अस्मिन् जगति ब्रह्म विहाय अन्यत् किमपि नास्ति येन जगतः सृष्टिः स्यात्। आदौ तु केवलं पुरुषः, प्रकृतिः, सत्ताद्वयम् एव आसीत्। सत्ताद्वयं विहाय अन्यत् किमपि नास्ति इति कृत्वा जगतः सृष्टेः मूलकारणं, मूलसामग्री तु चैतन्यम् एव। तर्हि तदेव केवलं चैतन्यम् एव कार्यकारणतत्वात् परं वर्तते। वायोः, जलस्य, पृथ्व्याः, मनुष्यस्य सर्वेषां कार्यकारणभावः वर्तते। एका एव सत्ता वर्तते यस्य कार्यकारणभावः नास्ति, सा सत्ता का इति चेत् सा सत्ता अस्ति
पुरुषः सत्ता पुरुषः अस्ति। अपि च अत्र अन्यपि विषयः अस्ति यद् यदि किमपि आगतं चेत् तत् शून्यात् किमपि न आगन्तुं शक्यते। इत्युक्ते मनुष्येषु चैतन्यं वर्तते, तद् अकस्मात् शून्यात् कुतश्चित् चैतन्यम् आगतम् इति वक्तुं न शक्यते। तादृशं कुत्रापि न दृश्यते। किमपि कस्माच्चित् एव किमपि आयाति, शून्यात् किमपि न आगन्तुं शक्नुमः, न आगन्तुं शक्नोति। लोके अपि तथा एव व्यवहारः, किमपि शून्यात् किमपि न आयाति। किमपि अस्ति तस्मात् किमपि तस्य परिवर्तितरूपं किमपि अन्यत् भवति इति अयं सिद्धान्तः सर्वत्र वर्तते। किमपि शून्यात् किमपि न आगन्तुं शक्नोति। तर्हि मनुष्येषु चैतन्यमपि शून्यात् आगतम् इति वक्तुं न शक्यते। तस्य कारणम् अवश्यं स्यात्। कारणं विना किमपि कार्यं न भवति इति कृत्वा तस्य कारणं किम् इति प्रश्ने सति तस्य कारणम् अस्ति आकाशः। आकाशे चैतन्यं कुत्र, आकाशः कार्यम् इति चेत् कारणं किम् इति चेत् साक्षात् पुरुषः एव कारणम् इति क्रमेण सोपानेन वयं पूर्वभूतं प्रति गच्छामः चेत् अत्र यतोहि तदेव पूर्वम् आसीत्, तस्य अनन्तरम् एतद् आगतम् इति कृत्वा पूर्वक्षणे यदस्ति तदेव तस्य कारणं, पूर्वं यदस्ति तदेव अपरस्य कारणम् इति अस्माभिः अङ्गीकर्तव्यं। तर्हि मनुष्येषु चैतन्यम् अस्ति, कुतः अस्ति चेत् तत्तु आकाशात् चैतन्यं। तर्हि किञ्चित् अग्रे गच्छामः। किं सरला भगिनी पठति वा? भगिनी अद्य केवलं शृणोमि अहम्। ओ एवं वा, अस्तु, क्षम्यतां, नमस्कारः। नास्ति चिन्ता भगिनि। प्रिया भगिनी पठितुं शक्नोति वा? न शक्नोति वा प्रिया भगिनी? आं भगिनी, न शक्नोमि भगिनी, क्षम्यताम्। अस्तु, तर्हि विजया भगिनी पठतु। आं महोदय। सगुणब्रह्म गुणयुक्तं चैतन्यं जगतः सृष्टेः कारणमस्ति। अर्थात् सगुणब्रह्मणः जगत् उत्पन्नं, किन्तु यदि सगुणब्रह्मणा वा भगवता वा जगत् निर्मितः, तर्हि यस्मात् पदार्थात् जगत् निर्मितम् आसीत् तस्य पदार्थस्य वा द्रव्यस्य वा उपलभ्यत्वस्य विषये अतीव प्रासङ्गिकः प्रश्नः उत्पद्यते। यथा प्रासङ्गिकः प्रश्नः उत्पद्यते। यथा कुम्भकारस्य घटननिर्माणार्थं मृत्तिकायाः आवश्यकता भवति, तथा जगतः निर्माणार्थं सगुणब्रह्मणः अपि काचित् सामग्री आवश्यकी। पृथिव्याः कुम्भकारः स्वस्य मृत्तिकां लभते, अतः सगुणब्रह्मणा अपि अन्यतरस्य सामग्री प्राप्ता किम्? यस्मात् स्वामीतः सा सामग्री सगुणब्रह्मणा ऋणरूपेण गृहीताः, सः स्वामी च सगुणब्रह्मणः अस्तित्वात् पूर्वमपि स्यात्। अयं स्वामी सगुणब्रह्मणः अपेक्षया बृहत्तरः इति अङ्गीकरणीयम्, अन्यथा सगुणब्रह्मणः पार्श्वे न लभ्यते। ब्रह्मकारणरहितम् इति पूर्वमेव स्वीकृतम्। ब्रह्मणः पूर्वं किमपि न आसीत्, अतः यस्याः सामग्र्याः जगत् निर्मितं सा सामग्री ब्रह्मणः पूर्वं न भवितुं शक्नोति। का सामग्री स्यात् यस्याः सगुणब्रह्मणा एतत् जगत् निर्मितं, यदि तस्मात् प्राक् वा परं वा किमपि न आसीत्, एतस्य दृश्यमानस्य जगतः निर्माणं शून्यात् न भवितुं शक्नोति।
एकमात्रं द्रव्यं यत् उपलब्धम् आसीत् सगुणब्रह्मणः पार्श्वे सृष्ट्यर्थं तत् केवलं स्वात्मा एव आसीत्। अतः एतत् स्वीकरणीयं यत् एषा सृष्टिः केवलं सगुणब्रह्मणः एव रूपान्तरिक्तरूपं रूपान्तरितरूपं रिक्तं न रूपान्तरितरूपम् इत्युक्ते भिन्नरूपम् इत्यर्थः। अस्तु महोदय, यत् वयं जगति प्राप्नुमः अत्र सगुणब्रह्म गुणयुक्तं चैतन्यं जगतः सृष्टेः कारणमस्ति। इदानीम् अत्र सृष्टिः अस्ति, अतः तत्र चैतन्यं गुणयुक्तं भवति सगुणब्रह्मणः कृते। अर्थात् सगुणब्रह्मणः जगत् उत्पन्नम् इति वयं जानीमः। अत्र सगुणब्रह्मणः एव अत्र जगत् उत्पन्नं भवति इति। किन्तु यदि सगुणब्रह्मणा वा भगवता वा जगत् निर्मितं तर्हि यस्मात् पदार्थात् जगत् निर्मितमासीत् तस्य पदार्थस्य वा द्रव्यस्य वा उपलभ्यत्वस्य विषये अतीव प्रासङ्गिकः प्रश्नः उत्पद्यते। अत्र जगत् सृष्टिः भगवता निर्मितं वा सगुणब्रह्मणा निर्मितं वा इति तत्र प्रश्नः उदेति एव। यथा कुम्भकारस्य घटनिर्माणार्थं मृत्तिकायाः आवश्यकता भवति। अत्र कुम्भकारः अत्र घटं निर्माणार्थम् अत्र मृत्तिकायाः अवश्यं भवति एव। तदेव अत्र जगतः निर्माणार्थं सगुणब्रह्मणः अपि काचित् सामग्री आवश्यकी इति वयं जानीमः एव। अत्र निमित्तकारणम् उपादानकारणं सहकारिकारणम् इति अस्ति। अत्र कुम्भकारः निमित्तकारणभूतत्वेन घटनिर्माणार्थं कार्यं करोति स्म। अत्र सामग्री आवश्यकी एव, जगत् निर्माणार्थं वा घटनिर्माणार्थं वा अत्र सामग्री आवश्यकी इति। पृथिव्याः कुम्भकारः तस्य मृत्तिकां लभते। आम्, अतः सगुणब्रह्मणमपि अन्यस्मात् सामग्री प्राप्ता किं, यस्मात् स्वामीतः सामग्री स्वस्वामीतः खलु, स्वस्वामिनः यस्मात् स्वामितः भगवतः एव खलु। यस्मात् स्वामितः इत्युक्ते यस्मात् निर्गुणब्रह्मणः। निर्गुण सा सामग्री सगुणब्रह्मणा ऋणरूपेण गृहीता। अत्र स्वामीतः अस्ति, स्वामी अस्ति, तस्य ऋणरूपेण एव अत्र सगुणब्रह्मणः गृहीतः सामग्री सर्वं। सः स्वामी च सगुणब्रह्मणः अस्तित्वात् पूर्वम् अपि वयं जानीमः। सगुणब्रह्मणः अस्तित्वात् पूर्वमेव अत्र स्वामित्वं भवति इति। अयं स्वामी सगुणब्रह्मणः अपेक्षया बृहत्तर अङ्गीकरणीयम्। आम्, अत्र सगुणब्रह्मणः कृते स्वामी बृहत्तरः इति अत्र अङ्गीकरणीयमेव। किमर्थं चेत् ऋणरूपेण एव अत्र सर्वं स्वीकृतम्, अन्यथा सगुणब्रह्मणः पार्श्वे न लभ्यते। आम्, अत्र ब्रह्म कारणरहितम् इति पूर्वमेव वयं दृष्टवन्तः। कारणसहितं नास्ति, कारणरहितमेव। ब्रह्मणः पूर्वं किमपि न आसीत्, अतः तस्याः सामग्र्याः जगत् निर्मितं। सा सामग्री ब्रह्मणः पूर्वं न भवितुं शक्नोति।
अत्र पूर्वं भ्रमणः शून्यत्वेन एव तिष्ठति, अतः तत्र सामग्री भ्रमणः पूर्वं न भवितुं शक्नोति एव। का सामग्री स्यात् यस्याः सगुणभ्रमणः एतत् जगत् निर्मितं यदि तस्मात् प्राक् वा परं वा किमपि न आसीत्, एतत् सर्वं शून्यमेव, पूर्वमपि नास्ति अनन्तरमपि नास्ति, अत्र शून्यत्वेन अत्र आसीत्। शून्यत्वेन आसीत् इति न अर्थः। इत्युक्ते ब्रह्म विहाय आदौ ब्रह्म विहाय किमपि अन्यत् नासीत् खलु, सर्वदा ब्रह्म एव अस्ति। तर्हि ब्रह्म विहाय इदानीं जगतः निर्माणं करणीयं चेत् सामग्री आवश्यकी, तर्हि ब्रह्म विहाय अन्यत् किमपि नास्ति, अन्यत् किमपि नासीत्, तर्हि किं भवितुम् अर्हति सामग्री इति चेत् स्वयं ब्रह्म एव सामग्री अस्ति जगतः निर्माणार्थम्। आम् महोदय, प्रथमं जगत् पूर्वं, जगत् निर्माणार्थं पूर्वं सर्वमत्र शून्यत् रूपेण एव तिष्ठति, अनन्तरमेव शून्यरूपेण इत्युक्ते जगत् किमपि नासीत्, जगत् नासीत्, केवलं ब्रह्म एव आसीत्। शून्यत् रूपेण तिष्ठति इत्युक्ते केवलं ब्रह्म एव आसीत्, पूर्वं जगत् नासीत्, तर्हि ब्रह्म एव सामग्रीरूपेण स्वमेव स्वीकृत्य जगतः निर्माणं ब्रह्म एव करोति। पूर्वं शून्यमासीत् इति न अर्थः। एतस्य दृश्यमानस्य जगतः निर्माणं शून्यात् न भवितुं शक्नोति। अत्र जगतः निर्माणार्थं शून्यात् न भवितुं शक्नोति एव, एकमात्रं द्रव्यं शून्यात् न भवितुं शक्नोति इत्यस्य अर्थः कः इति चेत् जगतः निर्माणार्थं सामग्री अपेक्षिता इत्येव अर्थः अस्ति। इत्युक्ते किमपि करणीयं चेत् जगति अपि कस्यचित् पदार्थस्य उत्पत्तिः करणीया चेत् तदानीं तत्र पदार्थः अपेक्षितः खलु, सामग्री अपेक्षिता। सामग्री नास्ति चेत् उत्पत्तिः न भवति। एवं जगतः निर्माणार्थम् अपि सामग्री अपेक्षिता वर्तते। शून्यात् जगतः निर्माणं न भवितुम् अर्हति इति अस्ति। वदतु। एकमात्रं द्रव्यं यत् उपलब्धम् आसीत् सगुणब्रह्मणः पार्श्वे शिष्यर्थं, तत् केवलं स्वात्मा एव आसीत्। अत्र उपलब्धं द्रव्यं यत् उपलब्धम् अत्र आसीत्, यत् सगुणब्रह्मणस्य समीपे शिष्यर्थं केवलं स्व आत्मा एव आसीत्। अतः एतत् स्वीकरणीयं यत् एषा सृष्टिः केवलं सगुणब्रह्मणः एव अन्तरितरूपं वा किं महोदय? अत्र रूपान्तरितम् इत्युक्ते भिन्नरूपं, कार्यान्तरम् इति वयं वदामः। कार्यान्तरं भिन्नं रूपम् इत्यर्थः। वयं जगति प्राप्नुमः परिवर्तितरूपम्। अस्तु महोदय, धन्यवादः। इत्युक्ते अत्र आदौ केवलं निर्गुणब्रह्म एव आसीत् खलु, आदौ निर्गुणब्रह्म एव आसीत्। तदानीं तत्र प्रकृतिः अपि अस्ति, पुरुषः अपि अस्ति, परन्तु पुरुषः गुणरहितः अस्ति, यतोहि पुरुषेण अनुमतिः न दत्ता सृष्टेः कृते। तर्हि यदा पुरुषः जगतः निर्माणार्थम् अनुमतिं ददाति प्रकृतेः कृते, तदानीं प्रकृतेः गुणाः पुरुषं गुणान्वितं करोति। यदा पुरुषः गुणान्वितः भवति तदानीं जगतः सृष्टिः भवति। तर्हि निर्गुणब्रह्म बृहत्तरं वर्तते सगुणब्रह्मणः अपेक्षया। यथा तत्र अस्माभिः वारं वारं चिन्त्यते, तत्र समुद्रः अस्ति, समुद्रे सर्वत्र जलम् अस्ति, परन्तु एकस्मिन् स्थले तत्र वायुमण्डलस्य प्रभावेन हिमखण्डरूपेण तत्र भवति। एवं अत्र सम्पूर्णजलं यदस्ति समुद्रे तत्तु निर्गुणब्रह्म इति चिन्तयितुं शक्नुमः। तत्र केषुचित् स्थलेषु वायुमण्डलस्य प्रभावेन जलस्य परिवर्तितरूपं हिमखण्डरूपेण वर्तते। तत्र तर्हि
तत्र सगुणब्रह्मणः अपेक्षया निर्गुणब्रह्म इतोपि बृहत्तरं ब्रह्म एव सगुणब्रह्म अपि ब्रह्म एव निर्गुणब्रह्म अपि ब्रह्म एव इत्युक्ते भिन्नं भिन्नम् इति न द्वयमपि समानमेव परन्तु यत्र प्रकृतेः प्रभावः भवति तत्र जगतः सृष्टिः भवति तर्हि ब्रह्मविहाय अन्यत् किमपि नास्ति जगतः निर्माणार्थं तर्हि अत्र जगतः निर्माणं कथं कृतं ब्रह्मणा इति चेत् तर्हि तत्र सामग्री तु स्वयमेव अस्ति स्वयमेव तत्र सामग्रीरूपेण स्वीकृत्य जगतः निर्माणं कृतं यथा कुम्भकारः घटस्य निर्माणार्थं तत्र मृत्तिकां स्वीकरोति तर्हि एवं ब्रह्म जगतः निर्माणार्थं किं ब्रह्मणा स्वीकृतम् इति चेत् तत्र ब्रह्मणा स्वमेव स्वीकरोति इत्युक्ते कस्यचित् पदार्थस्य निर्माणार्थं कारणद्वयं तत्र भिन्नभिन्नकारणानि भवन्ति खलु तर्हि अत्र उपादानकारणं निमित्तकारणं सहकारिकारणानि इति भिन्नकारणानि भवन्ति तर्हि उपादानकारणं मेटीरियल् कास्ट् किं भवति जगतः निर्माणार्थं मेटीरियल् कास्ट् किं भवति इति चेत् तत्र ब्रह्म एव तत्र मेटीरियल् ब्रह्म एव अस्ति निमित्तकारणं किम् इति चेत् ब्रह्म एव तर्हि सहकारी उपादानकारणं प्रकृतिः अन्ततो गत्वा सगुणब्रह्म निर्गुणब्रह्मणः एव सगुणब्रह्म आगतं कथम् आगतम् इति चेत् यदा प्रकृतेः गुणस्य प्रभावः ब्रह्मणि भवति तदानीं सगुणब्रह्म भवति तर्हि इत्युक्ते सगुणब्रह्म ब्रह्मणः आगतम् इति वयं वदामः चेत् इत्युक्ते भिन्नभिन्नम् इति नास्ति इत्युक्ते सगुणब्रह्म भिन्नं निर्गुणब्रह्म भिन्नम् इति नास्ति तत्र जलस्य उदाहरणं सर्वदा स्मर्तव्यं सागरस्य उदाहरणं तत्र सर्वत्र जलम् अस्ति परन्तु हिमखण्डः केषुचित् स्थलेषु हिमखण्डः दृश्यते हिमखण्डः कथम् आगतः इति चेत् प्रकृतेः प्रभावेण एव हिमखण्डः आगतः तर्हि हिमखण्डः जलात् भिन्नम् इति नास्ति तर्हि सगुणब्रह्म निर्गुणब्रह्मणः आगतम् इत्युक्ते साक्षात् तस्य उत्पत्तिः इति नास्ति इत्युक्ते प्रकृतेः प्रभावेण तस्य किञ्चित् तत्र विलक्षणकार्यम् अस्ति विलक्षणस्थितिः अस्ति तस्य तत्र इति एवमेव अस्माभिः अवगन्तव्यम् इत्युक्ते तत्र सगुणब्रह्मणः आदिः अस्ति इति नास्ति आदिः अस्ति अन्तः अस्ति इति नास्ति सगुणब्रह्म सर्वदा अस्ति तादृशसमयः नास्ति यत्र सगुणब्रह्म नास्ति तादृशसमयः नास्ति यत्र सृष्टिः नास्ति सृष्टिः सर्वदा अस्ति एव सगुणब्रह्म एव ब्रह्म तर्हि सगुणब्रह्म कारणमस्ति यथा तत्र कुलालः कारणमस्ति घटस्य निर्माणार्थं तत्र मृत्तिका सामग्री अस्ति एवं जगतः निर्माणार्थं सामग्री सगुणब्रह्म अस्ति निमित्तकारणं केन जगतः निर्माणं कृतम् इति चेत् निमित्तकारणं किम् इति चेत् ब्रह्म एव निमित्तकारणं तर्हि यदा तत्र निर्गुणब्रह्मणः गुणान्वितः निर्गुणब्रह्म यदा प्रकृतेः प्रभावेन गुणस्य प्रभावेन गुणान्वितः भवति तदानीं सः सगुणब्रह्म भवति तर्हि अत्र निर्गुणपुरुषः एव अत्र मृत्तिका अस्ति मृत्तिकारूपेण अस्ति यथा घटस्य निर्माणार्थं मृत्तिका अपेक्षिता एवं निर्गुणपुरुषः एव मृत्तिका अस्ति तर्हि सर्वं ब्रह्मणः एव आगतं तर्हि अन्ततो गत्वा एकमेव कारणं तत्तु ब्रह्म एव सर्वस्य जगतः कारणं सर्वस्य स्रोतः ब्रह्म एव निर्गुणब्रह्म सगुणब्रह्मणः अपेक्षया बृहत्तरम् इति किमर्थं तथा उक्तम् इति चेत् सर्वत्र सृष्टिः भवति इति नास्ति निर्गुण अवस्थायां पुरुषः वर्तते परन्तु केषुचित् स्थलेषु सगुणब्रह्मरूपेण वर्तते यदा गुणान्वितः भवति पुरुषः इति वक्तुं शक्नुमः तर्हि इत्युक्ते सर्वस्य वस्तुनः कार्यकारणं वर्तते तर्हि इदानीं घटः कार्यं चेत् तस्य कारणमस्ति मृत्तिका तर्हि मृत्तिका कुतः आगतः इति चेत् पृथ्वीतः आगतः पृथ्वी कुतः इति चेत् पूर्वस्मात् भूतात् इति एवं क्रमेण वयं पश्यामः चेत् अन्ततो गत्वा सर्वस्य कारणम् अस्ति ब्रह्म सर्वं ब्रह्मणः एव आगतम् इति वक्तुं शक्नुमः अत्र अवगतं वा इदानीं
अत्र स्थगनं कुर्मः। कोऽपि प्रश्नः अस्ति वा अत्र? अस्तु तर्हि अस्ति महोदय। नमस्कारः, धन्यवादः। धन्यवादः। अस्तु अस्तु तर्हि धन्यवादः, नमस्कारः। नमस्कारः। नमस्कारः।